श्री गणेशाय नमः। श्री दुर्गादेव्यै नमः। महिषमर्दिनी कवचम् विनियोगः। ॐ महिषमर्दिन्याः कवचस्य भगवान् महाकालऋषिः अनुष्टुप् छन्दः आद्याशक्तिः महिषमर्दिनी देवता चतुर्वर्गफलावाप्त्यर्थे विनियोगः। ॐ क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी हीकारे पातु वदने हिङ्गुलासुरनायिका सकारे पातु मां श्वेता जिह्वायां चापराजिता मकारे पातु मां देवी मर्दिनी सुरनायिका दिकारे पातु मां देवी सावित्री फलदायिनी निकारे पातु मां नित्या हृदये वासपार्श्वयोः नाभौ लिङ्गे गुदे कण्ठे कर्णयोस्पृष्ठयोस्तथा शिखायां कवचे पातो मुस्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्तिसमन्विता कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिशो श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशानी गगने पातु सर्वदा नन्दिनी पातु सततं मुद्रा पातु सदा मम कृत्तिका पातु सततमभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र देव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्राः पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्या पातु सततं सिद्धाः पातु सदा मम सर्वत्र सर्वदा पातु देवी महिषमर्दिनी इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं सर्वत्र सुलभा विद्या कवचं दुर्लभं महत् सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे ह्यतिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी नस्तवं दर्शयेद्दिव्यं कवचं सुरदुर्लभम् यत्र तत्र न वक्तव्यं शङ्करेण च भासितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्रापराङ्मुखा यान्ति शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुङ्कुमेन भोर्जपत्रे महेश्वरी लिखित्वा शुभयोगेन ब्राह्मेन्द्रे वैधृतौ तथा आयुष्मत्सिद्धयोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्रययोगेषु तथा पूर्वात्रयेषु च। अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पञ्चमी तिथौ अमायां वा पौर्णिमायां निशायां प्रान्तरे तथा एकलिङ्गे श्मशाने च शून्यागारे शिवालये गुरूणां वैष्णवैर्वापि स्वयंभो कुसुमेस्तथा शुक्लैर्वा रक्तकुसुमैश्चन्दनैरक्तसंयुतैः सवाङ्गरचिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्यात् शङ्करेणैव भासितम्। कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद्विप्रान् धनवान् वेदपारगान्। आखेटकमुपाख्यानम् कुमार्यैव दिनत्रयम् सदा धरेन्महारक्षां कवचं सर्वकामदम्। नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादी मूको भवेद्दृष्टा राजा च सेवकायते। मासमेकं पठेद्यस्तो प्रत्यहं नियतः शुचिः। दिवा भवेद्धविष्यासि रात्रौ शक्तिः परायणः। षट्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा। षण्मासैर्वा त्रिभिर्मासैर्विद्वरो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। अरोगी बलवांश्चैव राजा तादासतामियात्। रजस्वलाभगे नित्यं जपेद्विद्यां समाहितः। एवं यः कुरुते धीमान् स एवं श्री सदाशिवः। विनियोगः। ॐ महिषमर्दिन्याः कवचस्य भगवान् महाकालऋषिः अनुष्टुप् छन्दः आद्याशक्तिः महिषमर्दिनी देवता। चतुर्वर्गफलावाप्त्यर्थे विनियोगः। ॐ क्लीं पातु मस्तके देवी कामिनी कामदायिनी। मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। हीकारे पातु वदने हिङ्गुलासुरनायिका। सकारे पातु मां श्वेता जिह्वायां चापराजिता। मकारे पातु मां देवी मर्दिनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्या हृदये वासपार्श्वयोः। नाभौ लिङ्गे गुदे कण्ठे कर्णयोस्पृष्ठयोस्तथा। शिखायां कवचे पातु मुस्वजङ्घायुगे तथा। सर्वाङ्गे पातु मां स्वाहा सर्वशक्तिसमन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिशो। श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्रा पातु सदा मम। कृत्तिका पातु सततमभया सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र देव्यङ्गे नवशक्तयः। शक्तयः पातु सततं मुद्राः पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्या पातु सततं सिद्धाः पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदं। यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। सठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे ह्यतिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी। नस्तवं दर्शयेद्दिव्यं कवचं सुरदुर्लभम्। यत्र तत्र न वक्तव्यं शङ्करेण च भासितं। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात्। मन्त्रापराङ्मुखा यान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत्तस्य तस्माद्यत्नेन गोपयेत्। गोरोचना कुङ्कुमेन भोर्जपत्रे महेश्वरी। लिखित्वा शुभयोगेन ब्राह्मेन्द्रे वैधृतौ तथा। आयुष्मत्सिद्धयोगे च बालवे कौलवेऽपि वा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्रययोगेषु तथा पूर्वात्रयेषु च। अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ। अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पञ्चमी तिथौ। अमायां वा पौर्णिमायां निशायां प्रान्तरे तथा। एकलिङ्गे श्मशाने च शून्यागारे शिवालये। गुरूणां वैष्णवैर्वापि स्वयंभो कुसुमेस्तथा। शुक्लैर्वा रक्तकुसुमैश्चन्दनैरक्तसंयुतैः। सवाङ्गरचिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्यात् शङ्करेणैव भासितम्। कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च। पठित्वा पूजयेद्विप्रान् धनवान् वेदपारगान्। आखेटकमुपाख्यानं कुमार्यैव दिनत्रयम्। सदा धरेन्महारक्षां कवचं सर्वकामदम्। नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित्। वादी मूको भवेद्दृष्टा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद्धविष्यासि रात्रौ शक्तिः परायणः। षट्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा। षण्मासैर्वा त्रिभिर्मासैर्विद्वरो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। अरोगी बलवांश्चैव राजा तादासतामियात्। रजस्वलाभगे नित्यं जपेद्विद्यां समाहितः। एवं यः कुरुते धीमान् स एवं श्री सदाशिवः। विनियोगः। ॐ महिषमर्दिन्याः कवचस्य भगवान् महाकाल ऋषिः। अनुष्टुप् छन्दः। आद्याशक्तिः। महिषमर्दिनी देवता। चतुर्वर्गफलावाप्त्यर्थे विनियोगः। ॐ क्लीं पातु मस्तके देवी कामिनी कामदायिनी। मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। हीकारे पातु वदने हिङ्गुलासुरनायिका। सकारे पातु मां श्वेता जिह्वायां चापराजिता। मकारे पातु मां देवी मर्दिनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्या हृदये वासपार्श्वयोः। नाभौ लिङ्गे गुदे कण्ठे कर्णयोस्पृष्ठयोस्तथा। शिखायां कवचे पातु मुस्वजङ्घायुगे तथा। सर्वाङ्गे पातु मां स्वाहा सर्वशक्तिसमन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिशो। श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्रा पातु सदा मम। कृत्तिका पातु सततमभया सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र देव्यङ्गे नवशक्तयः। शक्तयः पातु सततं मुद्राः पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्या पातु सततं सिद्धाः पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदं। यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्नतः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। सठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे ह्यतिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी। नस्तवं दर्शयेद्दिव्यं कवचं सुरदुर्लभम्। यत्र तत्र न वक्तव्यं शङ्करेण च भासितं। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात्। मन्त्रापराङ्मुखा यान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत्तस्य तस्माद्यत्नेन गोपयेत्। गोरोचना कुङ्कुमेन भोर्जपत्रे महेश्वरी। लिखित्वा शुभयोगेन ब्राह्मेन्द्रे वैधृतौ तथा। आयुष्मत्सिद्धयोगे च बालवे कौलवेऽपि वा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्रययोगेषु तथा पूर्वात्रयेषु च। अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ। अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पञ्चमी तिथौ। अमायां वा पौर्णिमायां निशायां प्रान्तरे तथा। एकलिङ्गे श्मशाने च शून्यागारे शिवालये। गुरूणां वैष्णवैर्वापि स्वयंभो कुसुमैस्तथा शुक्लैर्वा रक्तकुसुमैश्चन्दनैरक्तसंयुतैः सवाङ्गरचिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्यात् शङ्करेणैव भासितम्। कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद्विप्रान् धनवान् वेदपारगान्। आखेटकमुपाख्यानम् कुमार्यैव दिनत्रयम् सदा धरयन्महारक्षां कवचं सर्वकामदम्। नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादी मूको भवेद्दृष्टा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद्धविष्यासि रात्रौ शक्तिः परायणः। षट्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा। षण्मासैर्वा त्रिभिर्मासैर्विद्वरो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। अरोगी बलवांश्चैव राजा तादासतामियात्। रजस्वलाभगे नित्यं जपेद्विद्यां समाहितः। एवं यः कुरुते धीमान् स एवं श्री सदाशिवः।